नमो भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्यने दौर्यप्तकेशाय च नमः सहस्राक्षाय च शतजन्मने च नमो गिरिशाय च शिविविष्टाय च नमो मेघोत्तमाय चेरुमते च नमो ह्रस्वाय च वामनाय च नमो बृहदे च वर्षेयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आदवेदाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ध्वाय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परदाय च नमो मध्यमाय च प्रकल्पाय च नमो जघन्याय च बुद्धियाय च नमः स्वोभ्याय च प्रतिसर्याय च नमो याम्नाय च क्षेम्याय च नमः गुरुवर्याय च कल्याय च नमः श्लोक्याय च वदान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च